सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन ग्रामः आसीत्। तत्र कपिलः नाम अजपालकः आसीत्। सः प्रतिदिनं प्रातः अजान् चारयितुम् अरण्यं नयति, सायङ्काले गोष्ठम् आनयति च। कपिलस्य अजेषु कश्चन दुष्टः अजशावकः आसीत्। सः सर्वदा अजसमूहात् दूरं गत्वा अरण्ये विहारं कर्तुम् इच्छति। तस्य माता सर्वदा तं निवारयति, वदति च, वत्स, एकाकी अरण्यम् आगच्छतु, तत्र हिंस्राः, वृकाः, शृगालाश्च सन्ति, ते भवन्तं मारयन्ति इति। एवं मात्रा बहुवारं बोधितः अपि सः अजशावकः कदाचित् कपिलः अपि यथा न जानाति तथा अरण्यं प्राविशत्येव। अरण्ये सर्वत्र हरिद्वर्णानि तरुलतादीनि दृष्टवतः तस्य आनन्दः वर्णनातीतः आसीत्। सः सन्तोषेण मे मे इति शब्दं कुर्वन् अग्रे गतवान्। तदा एव कश्चन महाकायः वृकः पुरतः आगतवान्। तस्य दर्शनेन एव अजशावकः भीतः अभवत्। मातुः वचनानि स्मरन् सः इदानीमेव मम मरणं भवति इति निश्चितवान्। तथापि कथमपि आत्मरक्षणस्य प्रयत्नं करोमि इति विचिन्त्य एकम् उपायं कृतवान्। तस्य शरीरं भीत्या स्वयमेव कम्पते स्म। सः तत् इतोपि वेगेन कम्पयन् मे मे इति उच्चैः क्रन्दन् कर्तितः वृक्षः इव अधः न्यपतत्। तस्यामेव अवस्थायां सः, भोः भ्रातरः, कोऽपि मह्यं जलं यच्छन्तु, मया अज्ञानेन विषपर्णानि खादितानि, मम शरीरं विषमयं जातं, कण्ठः शुष्कः जायते, मम पुरतः एव तानि विषपर्णानि खादित्वा अन्यः अजः मृतः एव। मृतस्य तस्य शरीरात् मांसं खादितुम् उद्युक्तः काकः अपि चञ्चुस्पर्शमात्रेण एव मृतः। ममापि सर्वम् अङ्गम् इदानीं विषमयं जातम्, अहं म्रिये, केऽपि साहाय्यं कुर्वन्तु इति वदन् निश्चेष्टः सन् अतिष्ठत्। तद्दृष्ट्वा सः वृकः अचिन्तयत्, यदि एतस्य मांसं खादामि तर्हि अहमपि मृतः भविष्यामि। दैवात् एषः विषयः मया पूर्वमेव ज्ञातः, अतः रक्षितः अहम्। एवं चिन्तयित्वा सः ततः अधावत्। वृकस्य गमनानन्तरम् अजशावकः शनैः नेत्रे उन्मील्य परितः दृष्ट्वा शीघ्रमेव धावनं कुर्वन् गोष्ठं प्राप्नोत्। पुनः कदापि सः मातुः वचनं न उपेक्षितवान्।